ప్రణవ స్వరూపుడు అయ్యప్ప, పంచగిరీశుడు అయ్యప్ప. పట్టబంధమున మెరిసేను పరమానందం పంచేను ప్రణవ స్వరూపుడు అయ్యప్ప, పంచగిరీశుడు అయ్యప్ప. పట్టబంధమున మెరిసేను పరమానందం పంచేను. హర ఓం హరి ఓం అయ్యప్ప, అభయప్రదాత అయ్యప్ప, అభిషేక ప్రియ అయ్యప్ప, ఆనందరూప అయ్యప్ప, ఆనందరూప అయ్యప్ప, ప్రణవ స్వరూపుడు అయ్యప్ప. శివకేశవుల ప్రియసుతుడు, అద్వైతానికి ఆకృతుడు. శివబీజమున శోభించేను, హరితేజమున తెలిసేను. అద్వైతానికి ఆకారంగా సాకారంగా తెలిసేను. అద్వైతానికి ఆకారంగా సాకారంగా తెలిసేను. నిర్గుణ తత్వమున నిలిచేను, నిఖిల జగతిని కాచేను. ప్రణవ స్వరూపుడు అయ్యప్ప, పంచగిరీశుడు అయ్యప్ప. పట్టబంధమున మెరిసేను పరమానందం పంచేను ప్రణవ స్వరూపుడు అయ్యప్ప. శాస్తాగా గుపించి దైవ కార్యానికి కదిలేను. మహిషి మదమణ చమనుజా లోకానికి చేరేను. పందళ రాజుకు పుత్రుడుగా పాండ్యవంశమును పాలించా. పందళ రాజుకు పుత్రుడుగా పాండ్యవంశమును పాలించా. కారడవుల కన్నుల తెలిసే మణిహారమున మెరిసేను ప్రణవ స్వరూపుడు అయ్యప్ప, పంచగిరీశుడు అయ్యప్ప. పట్టబంధమున మెరిసేను పరమానందం పంచేను ప్రణవ స్వరూపుడు అయ్యప్ప. మణికంఠుడిగా పేరొంది మరి మరి ముచ్చట గొలిపేను. మన్ననతోనే మసలేను, మధురానుభూతి పంచేను. మహిషి మర్దనం గుర్తెరిగి దైవ కార్యమున దృష్టుంచి. మహిషి మర్దనం గుర్తెరిగి దైవ కార్యమున దృష్టుంచి రాజ్యాభిషేకం త్యజించే రణము బాటలో పయనించే ప్రణవ స్వరూపుడు అయ్యప్ప, పంచగిరీశుడు అయ్యప్ప. పట్టబంధమున మెరిసేను పరమానందం పంచేను ప్రణవ స్వరూపుడు అయ్యప్ప. Hare భాసించే పదునెట్టాంబడి సృష్టించే పంచాభిషేకాల ప్రభవించే శబరిగిరిని వెలిగేను శరణు ఘోషతో మురిసేను శబరిగిరిని వెలిగేను శరణు ఘోషతో మురిసేను శరణని పలికే చరణమంటిన శరణముజొచ్చి కాచేను ప్రణవ స్వరూపుడు అయ్యప్ప పంచగిరీశుడు అయ్యప్ప పట్టబంధమున మెరిసేను పరమానందం పంచేను ప్రణవ స్వరూపుడు అయ్యప్ప. పంచేను జ్ఞాన జ్యోతిగా వెలిగేను జగతిని జాగృతి చేసేను మండల పూజను తెలిసేను మకర జ్యోతిగా వెలిగేను మండల పూజను తెలిసేను మకర జ్యోతిగా వెలిగేను సంధ్య వేళలో సందడిగా దర్శన భాగ్యమునొసగేను ప్రణవ స్వరూపుడు అయ్యప్ప పంచగిరీశుడు అయ్యప్ప పట్టబంధమున మెరిసేను పరమానందం పంచేను ప్రణవ స్వరూపుడు అయ్యప్ప. చేసేను పుణ్యనదుల చెంతను నిలిపి పావన చరితగా తెలిపేను అలంకారముల కందేను విష్ణు తత్వమున విరిసేను అలంకారముల కందేను విష్ణు తత్వమున విరిసేను మోహన కళల భాసించ మోమున మోదము కూర్చేను ప్రణవ స్వరూపుడు అయ్యప్ప పంచగిరీశుడు అయ్యప్ప పట్టబంధమున మెరిసేను పరమానందం పంచేను ప్రణవ స్వరూపుడు అయ్యప్ప. సర్వాభిషేకాల శోభితుడు సుందర రూప ప్రకాశితుడు శుభములు కూర్చే శివసుతుడు అభయమును సగే హరిహరుడు భక్త రక్షణే ధ్యేయంగా మండల దీక్షను ఎరిగించి భక్త రక్షణే ధ్యేయంగా మండల దీక్షను ఎరిగించి నియమ నిష్టలను బోధించే నిజమగు మార్గము నెరిగించే ప్రణవ స్వరూపుడు అయ్యప్ప పంచగిరీశుడు అయ్యప్ప పట్టబంధమున మెరిసేను పరమానందం పంచేను ప్రణవ స్వరూపుడు అయ్యప్ప. ఉదెంచి మాలధారణ తెలిపేను, నియమాల తోరణం చూపేను, భక్తి మార్గమున నడిపించి ఏకవస్త్రమును ఎరిగించి, భక్తి మార్గమున నడిపించి ఏకవస్త్రమును ఎరిగించి, నీలి వస్త్రమును సూచించి నియమ పాలన బోధించే ప్రణవ స్వరూపుడు అయ్యప్ప, పంచగిరీశుడు అయ్యప్ప. పట్టబంధమున మెరిసేను, పరమానందం పంచేను, ప్రణవ స్వరూపుడు అయ్యప్ప. పాటిస్తూ ఏకభుక్తమును తెలిపేను, భూతల శయనం పలికేను, మండల పూజను తెలిసేను, మకర జ్యోతిగా వెలిగేను, మండల పూజను తెలిసేను, మకర జ్యోతిగా వెలిగేను, సంధ్య వేళలో సందడిగా దర్శన భాగ్యమునొసగేను, ప్రణవ స్వరూపుడు అయ్యప్ప, పంచగిరీశుడు అయ్యప్ప. పట్టబంధమున మెరిసేను, పరమానందం పంచేను, ప్రణవ స్వరూపుడు అయ్యప్ప. శరణం అయ్యప్ప, శబరిగిరీశ అయ్యప్ప, షణ్ముఖ సోదర అయ్యప్ప, శరణు ఘోష ప్రియ అయ్యప్ప, పంకజనేత్ర అయ్యప్ప, పందళ రాజా అయ్యప్ప, పంకజనేత్ర అయ్యప్ప, పందళ రాజా అయ్యప్ప, శరణం శరణం అయ్యప్ప, చరణమే శరణం అయ్యప్ప. ప్రణవ స్వరూపుడు అయ్యప్ప, పంచగిరీశుడు అయ్యప్ప. పట్టబంధమున మెరిసేను, పరమానందం పంచేను, ప్రణవ స్వరూపుడు అయ్యప్ప. हरिहरपुत्र अय्यप्प सहस्रनामस्तोत्रम्। अस्य श्री हरिहरपुत्र सहस्रनामस्तोत्रमालामन्त्रस्य अर्धनारीश्वर ऋषिः, अनुष्टुप् छन्दः, श्री हरिहरपुत्रो देवता, ह्रां बीजं, ह्रीं शक्तिः, ह्रूं कीलकं, श्री हरिहरपुत्र प्रसाद सिद्ध्यर्थे जपे विनियोगः। न्यासः ह्रां अङ्गुष्ठाभ्यां नमः, ह्रीं तज्जनेभ्यां नमः, ह्रूं मध्यमाभ्यां नमः, ह्रैं अनामिकाभ्यां करपृष्ठाभ्यां नमः। एवं हृदयादिन्यासः। ध्यानं ध्यायेदुमापति रमापति भाग्यपुत्रं वेत्रोज्ज्वलत्करतलं भसिताभिरामं विश्वैकवस्य वपुषं मृगया विनोदं वाञ्छानुरूपफलदं वरभूतनाथम् आस्यामकोमलविशालतनुं विचित्र वासोऽवसानमरुणोत्पलवामहस्तम् उत्तुङ्गरत्नमकुटं कुटिलाग्रकेशं शास्तारमिष्टवरदं शरणं प्रपद्ये। स्तोत्रम्। शिवपुत्रो महातेजाः शिवकार्यधुरन्धरः शिवप्रदः शिवज्ञानी शैवधर्मसुरक्षकः शङ्खधारी सुराध्यक्षश्चन्द्रमौलिः सुरोत्तमः कामेशः कामतेजस्वी कामादिफलसंयुतः कल्याणः कोमलाङ्गश्च कल्याणफलदायकः करुणाप्तिः कर्मदक्षः करुणारससागरः जगत्प्रियो जगद्रक्षो जगदानन्ददायकः जयादिशक्तिसंसेव्यो जनाह्लादो जगेशुकः जितेन्द्रियो जितक्रोधो जितदेवारिसङ्घकः जैमिन्यादृशसंसेव्यो जरामरणनाशकः जनार्दनसुतो ज्येष्ठो ज्येष्ठादिगणसेवितः जन्महीनो जितामित्रो जनकेनाभिपूजितः परमेष्ठी पशुपतिः पङ्कजासनपूजितः पुरहन्ता पुरत्राता परमैश्वर्यदायकः पवनादिसुरः सेव्यः पञ्चब्रह्मपरायणः पार्वतीतनयो ब्रह्म परानन्दः परात्परः ब्रह्मिष्ठो ज्ञाननिरतो गुणागुणनिरूपकः गुणाध्यक्षो गुणनिधिः गोपालेनाभिपूजितः गोरक्षको गोधनदो गजारूढो गजप्रियः गजग्रीवो गजस्कन्धो गभस्तिर्गोपतिप्रभुः ग्रामपालो गजाध्यक्षो दिग्गजेनाभिपूजितः गणाध्यक्षो गणपतिर्गवां पतिरहर्पतिः जटाधरो जलनिभो जैमिन्यैरभिपूजितः जलन्धरनिहन्ता च सोणाक्षः सोणवासकः सुराधिपः शोकहन्ता सौभाक्षः सूर्यतेजसः सुराचितः सुरैर्वन्द्यः सोणाङ्गः साल्मलीपतिः सुज्योतिः शरवीरज्ञः शरच्चन्द्रनिभाननः सनकादिमुनिध्येयः सर्वज्ञानप्रदो विभुः हलायुधो हंसनिभो हा हा हो हो मुखस्तुतः हरिर्हरप्रियो हंसो हर्यक्षासनतत्परः पावनः पावकनिभो भक्तपापविनाशनः भसिताङ्गो भयत्राता भानुमान् भयनाशनः त्रिपुण्ड्रकस्त्रिनयनस्त्रिपुण्ड्राङ्कितमस्तकः त्रिपुरज्ञो देववरो देवारिकुलनाशकः देवसेनाधिपस्तेजस्तेजो रासिद्धसाननः दारुणो दोषहन्ता च दोर्दण्डो दण्डनायकः धनुष्पाणिद्धराध्यक्षो धनिको धर्मवत्सलः धर्मज्ञो धर्मनिरतो धनुःशास्त्रपरायणः स्थूलकर्णस्थूलतनुस्थूलाक्षस्थूलबाहुकः तनुत्तमस्तनुत्राणस्तारकस्तेजसाम्पतिः योगीश्वरो योगनिधिर्योगीशो योगसंयुतः। कामत्तो मलयाचलवास भोः। मन्दारकुसुमप्रख्यो मन्दमारुतसेवितः। महाभासो महावक्षा मनोहरमदार्चितः। महोन्नतो महाकायो महानेत्रो महाहनुः। मारुत्पूज्यो मानधनो मोहनो मोक्षदायकः। मित्रो मेधामहौजस्वी महावर्षप्रदायकः। भाषको भाष्यशास्त्रज्ञो भानुमान् भानुतेजसः। भिषक् भवानि पुत्रश्च भवतारणकारणः। नीलाम्बरो नीलनिभो नीलग्रीवो निरञ्जनः। नेत्रत्रयो निषादज्ञो नानारत्नोपशोभितः। रत्नप्रभो रमापुत्रो रमया परितोषितः। राजसेव्यो राजधन रणदोर्दण्डमण्डितः। रमणो रेणुकासेव्यो रजनीचरदारणः। ईशानैभरात्सेव्य ईषणात्रयनाशनः। इडावासो हेमनिभो हैमप्राकारशोभितः। हयप्रियो हयग्रीवो हंसो हरिहरात्मजः। हाटकस्फटिकप्रख्यो हंसारूढेन सेवितः। वनवासो वनाध्यक्षो वामदेवो वराननः। वैवस्वतपतिर्विष्णु विराड्रूपो विशाम्पतिः। वेणुनादो वरग्रीवो वराभयकरान्वितः। वत्सस्वी विपुलग्रीवो विपुलाक्षो विनोदवान्। वैणवारण्यवासश्च वामदेवेन सेवितः। वेत्रहस्तो वेदनिधिर्वंसदेवो वराङ्गकः। ह्रींकारो ह्रीं मनाहृष्टो हिरण्यो हेमसम्भवः। हुतासो हुतनिष्पन्नो हृंकाराकृतिसुप्रभः। हव्यवाहो हव्यकरश्चाट्टहासो पराहतः। अणुरूपो रूपकरश्चाजरो तनुरूपकः। हंसमन्त्रश्च हुतभुक् हेमाम्बरः सुलक्षणः। नीपप्रियो नीलवासा निधिपालो निरातपः। क्रोडहस्तस्तपस्त्राता तपोरक्षस्तसाह्वयः। मोद्धाभिषिक्तो मानी च मन्त्ररूपो मृडो मनुः। मेधावी मेधसोमश्नु मकरो मकरालयः। मार्ताण्डो मञ्जुकेशश्च मासपालो महौषधिः। श्रोत्रियशोभमानश्च सविता सर्वदेशिकः। चन्द्रहासः शशिभासः समाधिकः। सुदन्तः सुकपोलश्च षड्वर्णसम्पदोऽधिपः। गरळः कालकण्ठश्च गोनेता गोमुखप्रभुः। कौशिकः कालदेवश्च क्रोशकः कौचभेदकः। क्रियाकरः कृपालुश्च करवीरकरेरुरः। कन्दर्पदर्पहारी च कामदाता कपालकः। कैलासवासो वरदो विरोचनो विभावसुः। बभ्रुवाहो बलाध्यक्ष फणामणिविभूषणः। सुन्दरः सुमुखः स्वच्छः सभासश्च सभाकरः। शरानिवृत्तः सक्राप्तः शरणागतपालकः। तीक्ष्णदंष्ट्रो दीर्घजिह्व पिङ्गलाक्षः पिशाचः। अभेद्यश्चाङ्गदाढ्यश्च भोजपालोऽथ भूपतिः। क्रुध्रनासो विषह्यश्च दिग्देहो दैन्यदाहकः। बडबापूरितमखो व्यापको विषमोचकः। असन्तः समरकृत्तः पुङ्गवः पङ्कजासनः। विश्वदर्पो निश्चिताज्ञो नागाभरणभूषितः। भरतो भैरवाकारो भरणो वामनक्रियः। सिंहास्य सिंहरूपश्च सेनापतिः सकारकः। सनातनसिद्धरूपे सिद्धधर्मपरायणः। आदित्यरूपश्चापद्नश्चामृताब्धिनिवासभूः। युवराजो योगिवर्या उषस्तेजावुडुप्रभः। देवादिदेवो दैवज्ञस्ताम्रोष्ठस्ताम्रलोचनः। पिङ्गलाक्षः पिञ्छचूडः फणामणिविभूषितः। भुजङ्गभूषणो भोगो भोगानन्दकरो व्ययः। पञ्चहस्तेन सम्पूज्य पञ्चबाणेन सेवितः। भवः सर्वो भानुमयः प्राजापत्यस्वरूपकः। स्वच्छन्दश्छन्दः शास्त्रज्ञो दान्तो देवमनुप्रभुः। दशभुक् च दशाध्यक्षो दानवानां विनाशनः। सहस्राक्षः शरोत्पन्नः शतानन्दसमागमः। गृध्रात्रिवासो गम्भीरो गन्धग्राहो गणेश्वरः। गोमेधो गण्डकावासो गोकुलैः परिवारितः। परिवेशः पदज्ञानी प्रियङ्गुद्रुमवासकः। गुहावासो गुरुवरो वन्दनीयो वदान्यकः। वृत्ताकारो वेणुपाणिर्वीणादण्डधरो हरः। हैमेट्यो होतृसुभगो हौत्रज्ञश्चौजसाम्पतिः। पवमानः प्रजातन्तुप्रदो दण्डविनाशनः। निमीठ्यो निमिषार्थज्ञो निमिषाकारकारणः। लिगुडाभो लिडाकारो लक्ष्मीवन्द्यो वरप्रभुः। इडाज्ञः पिङ्गळावासः सुषुम्नामध्यसम्भवः। भिक्षाटनो भीमवच्चावरकीर्तिः सभेश्वरः। वाचातीतो वरनिधिः परिवेत्ता प्रमाणकः। अप्रमेयो निरुद्धश्चाप्यनन्तादित्यसुप्रभः। वेषप्रियो विषग्राहो वरदानकरोत्तमः। विपिनो वेदसारश्च वेदान्तैः परितोषितः। वक्रागमो वत्सवचा बलदाता विमानवान्। वज्रकान्तो वंशकरो वटुरक्षाविशारदः। वप्रक्रीडो विप्रपोच्यो वेलाराशिश्च लालकः। कोलाहलक्रोडनेत्रक्रोडास्यश्च कपालभृत्। कुञ्जरेट्यो मञ्जुवासः क्रियमाणः क्रियाप्रदः। क्रीडानाथः कीलहस्तक्रोशमानो बलाधिकः। कनको होतृभागी च खवासः खचरखगः। गणको गुणिनिर्दुष्टो गुणत्यागी कुशाधिपः। पाटलः पत्रधारी च पलाशः पुत्रवर्धनः। पितृसच्चरितः श्रेष्ठः पापभस्मा पुनः शुचिः। फालनेत्रः फुल्लकेशः फुल्लकल्हारभूषितः। अणिसेव्यः पट्टभद्रः पटुर्वाग्मीवयोधिकः। चोरनाट्यश्चोरवेषश्चोरज्ञश्चौर्यवर्धनः। चञ्चलाक्षश्चामरको मरीचिर्मदगामिकः। मृडाभोमेशवाहश्च मैथिल्यो मोचको मनुः। मनुरूपो मन्त्रदेवो मन्त्रराशिर्महाधृढः। स्थूपिज्ञो धनदाता च देववन्द्यश्च तारणः। यज्ञप्रियो यमाध्यक्ष इभक्रीडैभेक्षणः। दधिप्रियो दुराधर्षो दारुपालो दनुजः। दामोदरो दामधरो दक्षिणामूर्तिरूपकः। सचीपूज्यः शङ्खकर्णश्चन्द्रचूडो मनुप्रियः। गुणरूपो गुणाकेशः कुलधर्मपरायणः। कालकण्ठो गाढगात्रो गोत्ररूपः कुलेश्वरः। आनन्दभैरवाराध्यो हयमेधफलप्रदः। दध्यन्नासक्तहृदयो गुणान्नप्रीतमानसः। घृतान्नासक्तहृदयो गौराङ्गो गर्वभञ्जकः। गणेशपूज्यो गगनः गणानां पतिरोचितः। छद्महीनः शशिरथः शत्रूणां पतिरङ्गिराः। चराचरमयः शान्तः शरभेशः शतातपः। वीराराध्यो वक्रगमो वेदाङ्गो वेदपारगः। पर्वतारोहणः पूषा परमेशः प्रजापतिः। भावज्ञो भवरोगज्ञो भवसागरतारणः। चिदग्निदेहश्चिद्रूपश्चिदानन्दश्चिदाकृतिः। नाट्यप्रियो नरपतिर्नरनारायणार्चितः। निषादराजो निहारो नेष्टानिष्ठुरभाषणः। निम्नप्रियो नीलनेत्रो नीलाङ्गो नीलकेशकः। सिंहाक्षः सर्वविघ्नेशः सामवेदपरायणः। सनकादिमुनिध्येयः सर्वरीशः षडाननः। स्वरूपः सुलभः स्वर्गः सचीनाथेन पूजितः। काकिनः कामदहनो दग्धपापोधराधिपः। दामग्रन्थेशतस्त्रीशस्तन्त्री पालश्च तारकः। ताम्राक्षस्तीक्ष्णदंश्रश्च तिलभोज्यस्तिलोदरः। मूण्डुकर्णो मृडाधीशो मेरुवर्णो महोदरः। मार्ताण्डभैरवाराध्यो मणिरूपो मरुद्वः। माशप्रियो मधुपानो मृणालो मोहिनीपतिः। महाकामेशतनयो माधवो मदगर्वितः। मूलाधाराम्बुजावासो मूलविद्यास्वरूपकः। स्वाधिष्ठानमयः स्वस्थः स्वस्तिवाक्यश्रुवायुधः। मणिपूराब्जनिलयो महाभैरवपूजितः। अनाहताब्जरसिको ह्रीङ्काररसपेशलः। भ्रूमध्यवासो भ्रूकान्तो भरद्वाजप्रपूजितः। सहस्राराम्बुजावासः सविता सामवाचकः। मुकुन्दश्च गुणातीतो गुणपूज्यो गुणाश्रयः। धन्यश्च धनभृत्ताहो धनदानकराम्बुजः। महाशयो महातीतो मायाहीनो मदाचितः। माठरो मोक्षफलदः सत्त्वैरिकुलनाशनः। पिङ्गळः पिञ्छचूडश्च पिशिताशपवित्रकः। पायसान्नप्रियः पर्वपक्षमासविभाजकः। वज्रघोषो वज्रकायो विरिञ्चो वरवक्षणः। विज्ञानकलिकावृन्दो विश्वरूपप्रदर्शकः। दम्भज्ञो दमघोषज्ञो दासपालस्तपौजसः। द्रोणकुम्भाभिषिक्तश्च द्रोहिनाशस्तपातुरः। महावीरेन्द्रवरदो महासंसारनाशनः। लाकिनी हाकिनी लब्धो लवणाम्भोधितारणः। काकिलः कालपाशज्ञः कर्मबन्धविमोचकः। मोचको मोहनिर्भिन्नो भगराध्यो बृहत्तनुः। अक्षयो क्रूरवरदो वक्रागमविनाशनः। डाकिनः सूर्यतेजस्वी सर्पघोषश्च सद्गुरुः। स्वतन्त्रः सर्वतन्त्रेशो दक्षिणादिगधीश्वरः। सच्चिदानन्दकलिकः प्रेमरूपः प्रियङ्करः। मिथ्या जगदधिष्ठानो मुक्तिदो मुक्तिरूपकः। मुमुक्षुः कर्मफलदो मार्गदक्षोऽथ कर्मठः। महाबुद्धो महाशुद्धः सुखवर्णः सुखप्रियः। सोमप्रियस्वरप्रीतः पर्वाराधनतत्परः। अजपोजनहंसश्च हलपाणिप्रपूजितः। अर्चितो वर्धनो वाग्मी वीरवेषो विधुप्रियः। लास्यप्रियो लयकरो लाभालाभविवर्जितः। पञ्चाननः पञ्चगूढः पञ्चयज्ञफलप्रदः। पाशहस्तः पावकेशः पर्जन्यसमगर्जनः। पापारिः परमोदारः प्रजेशः पङ्कनाशनः। नष्टकर्मा नष्टवैर इष्टसिद्धिप्रदायकः। नागाधीशो नष्टपापा इष्टनामविधायकः। सामरस्यश्चाप्रमेयः शाषण्डी पर्वतप्रियः। पञ्चकृत्यपरः पाता पञ्चपञ्चातिशायिकः। पद्माक्षः पद्मवदनः पावकाभः प्रियङ्करः। कार्तस्वराङ्गो गौराङ्गो गौरीपुत्रो धनेश्वरः। गणेशाश्लिष्टदेहश्च सीतांशुः सुभदेदितिः। दक्षध्वंसो दक्षकरो वरः कात्यायनीसुतः। सुमुखो मार्गणो गर्भो गर्वभङ्गः कुशासनः। कुलपालपतिश्रेष्ठो पवमानः प्रजाधिपः। दशप्रियो निर्विकारो दीर्घकायो दिवाकरः। भेरीनादप्रियो बृन्दो बृहत्सेनः सुपालकः। सुब्रह्मा ब्रह्मरसिको रसज्ञो रजतात्रिभाः। तिमिरज्ञो मिहिराभो महानीलसमप्रभः। श्रीचन्दनविलिप्ताङ्गः श्रीपुत्रः श्रीतरुप्रियः। लाक्षावर्णो लसत्कर्णो रजनीध्वंसि सन्निभः। बिन्दुप्रियोऽम्बिकापुत्रो बैन्दवो बलनायकः। आपन्नतारकस्तप्तस्तप्तकृच्छफलप्रदः। मरुद्रुधो महाखर्वश्चीरवासाशिखिप्रियः। आयुष्माननघोदूत आयुर्वेदपरायणः। हंसः परमहंसश्चाप्यवधूताश्रमप्रियः। आशुवेगोऽश्वहृदयो हयधैर्यफलप्रदः। सुमुखो दुर्मुखो विज्ञो निर्विज्ञो विज्ञनाशनः। आर्यो नाथोर्यमाभासः फल्गुणः पाललोचनः। अरातिज्ञो घनग्रीवो ग्रीष्मसूर्यसमप्रभः। किरीटी कल्पशास्त्रज्ञः कल्पानलविधायकः। ज्ञानविज्ञानफलदो विरिञ्चारिविनाशनः। वीरमार्ताण्डवरदो वीरबाहुश्च पूर्वजः। वीरसिंहासनो विज्ञो वीरकार्योस्तदानवः। नरवीरसुहृद्भ्राता नागरत्नविभूषितः। वाचस्पतिः पुरारातिः संवत्तः समरेश्वरः। उरुवाग्नेह्युमापुत्र उडुलोकसुरक्षकः। शृङ्गाररससम्पूर्णः सिन्दूरतिलकाङ्कितः। कुङ्कुमाङ्कितसर्वाङ्गः कालकेयविनाशनः। मत्तनागप्रियो नेता नागगन्धर्वपूजितः। सुस्वप्नबोधको बोधो गौरी दुःस्वप्ननाशनः। चिन्ताराशिपरिध्वंसी चिन्तामणिविभूषितः। चराचरजगत्स्रष्टा चलत्कुण्डलकर्णयुक्। मुकुरास्यो मूलनिधिर्निधिद्वयनिषेवितः। नीराजनप्रीतमनाः नीलनेत्रो नयप्रदः। केदारेशः किरातश्च कालात्मा कल्पविग्रहः। कल्पान्तभैरवाराध्यः काकपत्रसरायुधः। कलाकाष्ठास्वरूपश्च ऋतुवर्षादिमासवान्। दिनेशमण्डलावासो वासवादिप्रपूजितः। बहुलस्तम्भकर्मज्ञः पञ्चाशद्वर्णरूपकः। चिन्ताहीनश्चिदाक्रान्तश्चारुपालो हलायुधः। बन्धोककुसुमप्रख्य परगर्वविभञ्जनः। विद्वत्तमो विराधज्ञः सचित्रश्चित्रकर्मकः। सङ्गीतलोलुपमना स्निग्धगम्भीरगर्जितः। तुङ्गवक्त्रस्तवरसश्चाभ्राभो भ्रमरेक्षणः। लीलाकमलहस्ताब्जो बालकुन्दविभूषितः। लोध्रप्रसवशुद्धाभः शिरीषकुसुमप्रियः। त्रासत्राणकरस्तत्त्वं तत्त्ववाक्यार्थबोधकः। वर्षीयांश्च विधिस्तुत्यो वेदान्तप्रतिपादकः। मूलभूतो मूलतत्त्वं मूलकारणविग्रहः। आदिनाथोक्षयफलपाणिजन्मापराजितः। गानप्रियो गानलोलो महेशो विज्ञमानसः। गिरिजास्तन्यरसिको गिरिराजवरस्तुतः। पीयूषकुम्भहस्ताब्जः पाशत्यागे चिरन्तनः। सुधालालसवक्त्राब्जः सुरध्रुवफलेप्सितः। रत्नहाटकभूषाङ्गो रावणादिप्रपूजितः। कनत्कालेश सुप्रीतः क्रौञ्चगर्वविनाशनः। अशेषजनसम्मोह आयुर्विद्याफलप्रदः। अवबद्धतुकूलां गोहारालङ्कृतकन्धरः केतके कुसुमप्रीतः कलभैः परिवारितः केकाप्रियः कार्तिकेयः सारङ्गनिनदप्रियः चातकालापसन्तुष्टश्च मरीमृगसेवितः आम्रकूटात्रिसञ्चारी चाम्नाय फलदायकः धृताक्षसूत्रपाणिश्चाप्यक्षिरोगविनाशनः मुकुन्दपोच्यो मोहाङ्गो मुनिमानसतोषितः तैलाभिषिक्तसुशिरास्तज्जनीमुद्रिकायुतः तटातकामनः प्रीतस्तमो गुणविनाशनः अनामयोऽप्यनादश्चाचुनाभो हुतप्रियः षाड्गुण्यपरिसम्पूर्णः सप्तास्वादिग्रहैः सुतः वीतशोकप्रसादज्ञः सप्तप्राणवरप्रदः सप्ताच्चिश्च त्रिनयनस्त्रिवेणी फलदायकः कृष्णवत्मा वेदमुखो दारुमण्डलमध्यगः वीरनूपुरपादाब्जो वीरकङ्कणपाणिमान् विश्वमूर्तिः शुद्धमुखः शुद्धभस्मानुलेपनः शुम्भध्वंसिनी सम्पूज्यो रक्तबीजकुलान्तकः निषादादिस्वरप्रेतः नमस्कारफलप्रदः भक्तारि पञ्चतादायी सज्जीकृतशरायुधः अभयङ्करमन्त्रज्ञः कुब्जिकामन्त्रविग्रहः धूम्रास्त्रश्चोग्रतेजस्वी दशकण्ठविनाशनः आसुगायुधहस्ताब्जो गदायुधकराम्बुजः पाशायुधसुपाणिश्च कपालायुधसद्भुजः सहस्रशीर्षवदनः सहस्रद्वयलोचनः नानाहेतिधनुष्पाणिः नानास्रग्भूषणप्रियः आश्यामकोमलतनूरारक्तापाङ्गलोचनः द्वादशाहक्रतुप्रीतः पौण्डरीकफलप्रदः आप्तोर्यामक्रतुमयश्चयनादिफलप्रदः पशुबन्धस्य फलदो वाजपेयात्मदैवतः आब्रह्मकीटजननावनात्मा चम्पकप्रियः पशुपाशविभागज्ञः परिज्ञानप्रदायकः कल्पेश्वरः कल्पवर्यो जातवेदा प्रभाकरः कुम्भेश्वरः कुम्भपाणि कुङ्कुमाक्तललाटकः शिलेध्रपत्रसङ्कासः सिंहवक्त्रप्रमर्दनः कोकिलक्वणनाकर्णे कालनाशनतत्परः नैयायिकमतज्ञश्च बौद्धसङ्घविनाशनः धृतहेमाब्जपाणिश्च होमसन्तुष्टमानसः पितृयज्ञस्य फलदः पितृवचनरक्षकः पदातिकर्मनिरतः पृषदाज्यप्रदायकः महासुरवधोद्युक्तः स्वास्त्रप्रत्यस्त्रवर्षकः महावर्षतिरोधानः नागाधृतकराम्बुजः नमः स्वाहा वषट्वौषट् पल्लवप्रतिपादकः महिरः शत्रुसग्रीवो महिरः शत्रुसस्थवः तन्त्रीवादनहस्ताग्रः सङ्गीतप्रीतमानसः चिदंशमुकुरावासो मणिकूटात्रिसञ्चरः लीलासञ्चारतनुको लिङ्गशास्त्रप्रवर्तकः राकेन्दुद्युतिसम्पन्नो यागकर्मफलप्रदः मैनाकगिरिसञ्चारे मधुवंशविनाशनः तालखण्डपुरावासः तमालनिभतैजसः। इति श्रीहरिहरपुत्रसहस्रनामस्तु।